नमो मित्राणि यन्त्रियार् ब्लागर्स् प्रति स्वागतम्। इदानीं वयं कुत्र गमिष्यामः इत्युक्ते चेन्नैनगरे तिरुवल्लिकेणी प्रदेशे विद्यमान बृन्दारण्यक्षेत्रं प्रत्येव गमिष्यामः। इतोपि सुलभतया अवगन्तव्यं चेत् तिरुवल्लिकेणी प्रदेशे विद्यमान श्री पार्थसारथि स्वामी मन्दिरं प्रति एव गमिष्यामः। बृन्दारण्यक्षेत्रे विद्यमान देवस्य नाम अस्ति पार्थसारथिः इति। भगवतः श्रीमन्नारायणस्य अवतारः कृष्णावतारः अस्ति। कृष्णावताररूपेण अस्मिन् बृन्दारण्यक्षेत्रे भगवान् अस्ति। अत्र पार्थसारथि स्वामिनः पत्नी अर्थात् देवी अस्ति अस्य मन्दिरस्य श्रीवेदवल्ली इति। भवतां समीपे एकः विषयः वक्तव्यः अस्ति। सः कः इत्युक्ते दक्षिणभारते विशेषतः तमिळ्नाडुराज्ये यत्र यत्र विष्णुमन्दिरम् अस्ति तत्रत्य देवान् पेरुमाळ् इति आह्वयन्ति। इदानीम् उदाहरणार्थं श्री पार्थसारथि पेरुमाळ् मन्दिरम् इति वदन्ति। देवं तमिळ् भाषया पेरुमाळ् इति आह्वयन्ति। तथैव देवीं संस्कृतभाषया वयम् अम्बा देवी इति वदामः। अत्रत्य विष्णुभक्ताः तायार् इति वदन्ति। तायार् इत्युक्ते अम्बा इत्येव, देवी इत्येव अर्थः। वेदवल्ली तायार्, नामगिरि तायार् इति आह्वयन्ति। अत्रत्य देवी अस्ति वेदवल्ली तायार् इति। तायार् इति पेरुमाळ् इति आह्वयन्ति। इदानीं वयं गृहात् प्रस्थानं कृतवन्तः मन्दिरं प्रति गच्छन्तः स्मः। मित्राणि, किमहम् एतावता आगतः इतोपि मन्दिरं न दर्शितवान् इति किल पश्यन्ति। वयं मन्दिरं गतवन्तः, देवं नतवन्तः, मन्दिरे उपविश्य प्रसादमपि खादितवन्तः। परन्तु किम् अभवत् इत्युक्ते मन्दिरस्य अन्तः दूरवाणी न नेतव्या इति उक्तवन्तः। मन्दिरं न प्रदर्शनीयम् इत्यपि उक्तवन्तः। मन्दिरम् अहं न दर्शितवान्, परन्तु मन्दिरस्य चरित्रम् अहम् इदानीं वदामि। एतत् मन्दिरं 5000 वर्षपुरातनम् अस्ति। अष्टोत्तरशतं दिव्यदेशेषु अन्यतमम्। किमर्थं पार्थसारथिः इति अस्य देवस्य नाम आगतम् इत्युक्ते महाभारते पार्थः नाम अर्जुनः इति। पार्थस्य सारथिः कः आसीत्? कृष्णपरमात्मा आसीत्। अतः सः कृष्णपरमात्मा अस्मिन् मन्दिरे देवरूपेण अस्ति। अतः अस्य देवस्य नाम पार्थसारथिः इति। लोके विद्यमान विष्णुमन्दिरेषु विद्यमानानां देवानां श्मश्रु न भवति, परन्तु अस्मिन् मन्दिरे विद्यमानस्य पार्थसारथेः श्मश्रु भवति। तदेव अस्य मन्दिरस्य वैशिष्ट्यम्। अस्य मन्दिरस्य मूलरूपः अस्ति वेङ्कटकृष्णः तथा रुक्मिणी च। एवं रीत्या एतद् मिनी ब्लाग् अत्र परिसमाप्यते। एतस्मिन् मिनी ब्लाग् मध्ये श्री पार्थसारथि स्वामी मन्दिरस्य कथामहं लघुरीत्या उक्तवान् अस्मि। मन्दिरं दर्शयितुं न शक्तवान्, अन्यथा कथामहं लघुरीत्या उक्तवान् अस्मि। अन्य एक मिनी ब्लाग् मध्ये मिलामः। राम राम।